तत्तो जायते सर्वं जगदिदं तत्तिष्ठति सर्वं जगदिदं त्वयैमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि स्वाहा त्वं गुणत्रयातीतः त्वम् अवस्त्रात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूद्भवस्वरो स्वाहा गणादीन् पूर्वमुच्चार्य भग्नादीन् तदनन्तरम् अनिस्वारः अग्नेयं तारेण रुद्धम् एतत्तवमनुस्वरूपम् यकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारान्तररूपम् बिन्दुरुत्तररूपम् नाथसन्धानम् सगुंहितासन्धिः सैषा गणेश विद्या गणक ऋषिः निश्रुगायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः स्वाहा